गच्छतस्तव कराद् अमृतं हरत्सु दैत्येषु तान् अशरणान् अनुनीय देवान्। सत्यस्तिरोदधि तदेव भवत्प्रभावात् उद्यत्स्वयुत्यकलः दितिजा बभूवुः। श्यामां रुचापि वयसापि तनुं ददानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्त्वदुरोजकुम्भे। का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशानभियाचतोमून्। विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसिता नदानीः। मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा। पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगतिभिः समदाः सुधां ताम्। अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु। त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधं व्यलावीः। त्वत्तः सुधाहरणयोग्यबलं परेषु दत्त्वा गते त्वयि सुरैः खलु देव्यगृह्णन्। घोरे तमूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः। त्वं कालनेमिमतमालिमुखान् जगन्त शक्रो जगान बलिजम्भवलान् सपाकान्। शुष्कार्त्रदुष्करवधेन मुचौ चलूने पेनेन नारदगिराण्यरुणो रणं त्वं। योषा वपुर्तनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः। भूतैः समं गिरिजया च गदपदं ते स्तुत्वाब्रवीतभिमतं त्वमतो विरोधाः। आरामसीमणि च गन्धुकघातलीला लोलायमाननयनां कमणीं मनोज्ञां। त्वामेव वीक्ष्य विगलद्वसनां मनोभूवेगात् अनङ्गरिपुरङ्ग समालिलिङ्ग। भूयोऽभिविधृतवतीम् उपधाव्य देवो वीर्यप्रमोक्षविगसत्परमात्तबोधः। त्वन्मानितस्तव महत्त्वमुवाच देव्यै तद्दादृशस्त्वमववातनिकेतनाथ। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। स्वामिये शरणमय्यप्पा।